मन्दस्मितशतकं श्लोकम् 68 श्रीकाञ्चीपुररत्नदीपकलिके धान्ये विश्वान्तरे चाकोरानि चराचरेश्वरि परं धन्यानि मन्यामहे कम्बाधीरकुटुम्बसङ्ग्रमकला शुञ्चूनि शञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमकषा आस्वादमादन्वते चैत्यप्रगरमा मासितोऽपि नमतां जात्यप्रधां तूनयन् रागव्यञ्जनये चलोऽपि गिरिजे वैमल्यमुल्लाशयन् लीलालाभपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षी स्मितरोचिषां तपसमुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेखलामुपरितं लीला कथं मन्दरं भ्रूवल्ली चलनं कटाक्षवलनं मन्दाक्षवीक्षार्चनं यद्वैदक्यदमूकेन मन्मदरिपुं सम्मोहयन्यञ्जसा श्रीकामाक्षी तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षी मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीदत्वेदिमशार्वभौमशरणी प्राकल्प्यम् अव्ययुषी चन्द्रोऽयं युवराजतां कलयते चेटीतुरं चन्द्रिका गङ्गा सा च सुधाजरी शकचरी शाद्रम्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्य प्रशान्तिं विना ध्वन्मन्दस्मितरोचिषा तनुमता कामाक्षिरोचिष्णुना छन्दाभोऽपि निवार्यते नववचः प्राचुर्यमङ्घूयते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः गान्धैव सन्दुक्ष्यते ज्योत्स्नारोचिरभि प्रदोषसमयं प्राप्यैव सम्पद्यते तव च त्वं नवमौतिकस्य परमं संस्कारतो दृश्यते कामाक्ष्यास्मिदधीतित विशदिमा नैषद्गिको भाषते प्राकाशं परमेश्वरप्रणयिनी ध्वन्मन्दहासस्त्रियः श्रीकामाक्षी मम क्षिणोतु ममता वैचक्षणीमक्षया यद्वीत्यैव निलीयते हिमकरो मेघोदरे शुद्धिकर गर्भे मौतिकमण्डली च शरली मध्ये मृणाली च शा हेरम्बे च गुगे च कर्षभरितं वात्सल्यमङ्गूरयन् मारद्रोहिणि भूरुषे सकभुवं प्रेमाङ्गुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुद्घालयत् कामाक्षी स्मितमञ्जसा तव कथं हारं मया गत्यते शङ्कृद्वद्विजराजगोप्यविरतं कुर्वन् विजयसङ्गमं वाणीपद्धति दूरकोऽपि सततं तत्साहाचर्यं वहन् अशान्तं पशुदुर्लभोऽपि कलयन् भक्त्यौ पशूनां रतिं श्रीकामाक्षी तव स्मितामृतरस शान्तो मयि स्पन्दता श्रीकामाक्षी महेश्वरे नृपम प्रेमाङ्गुरप्रग्रमं नित्यं यः प्रकटीकरोति स गजा मुन्निन्द्रयन्माधुरी तत्तादृक्तव मन्दहाससुषमा मादक्कदं मानिदां तन्मूर्तासुरनिम्नगां च कलिका मिन्दोचदां निन्दति।